श्री साईनाथ अष्टकम्। पत्रिग्रामसमुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहं। महोन्नतकुले जातं क्षीरां बुद्धिसमे शुभे द्विजराजं तमोघ्नं तं साईनाथं नमाम्यहम्। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहम्। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहम्। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापाः प्रणश्यन्ति साईनाथं नमाम्यहम्। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहम्। धनाढ्यान् च दरिद्रान्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहम्। समाधिस्थोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्यमहिमानन्तं साईनाथं नमाम्यहम्। इति श्री साईनाथ अष्टकं सम्पूर्णम्।